ॐ स्थिराय नमः। ॐ स्थाणवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ चर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वाङ्गाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवृत्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ शमशानवासिने नमः। ॐ भगवते नमः। ॐ खीचराय नमः। ॐ गोचराय नमः। ॐ अर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। ॐ उन्मत्तवेशप्रच्छन्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ ऋषिरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अन्तर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगर्दभये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चन्द्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ ग्रहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्रया नमस्कर्त्रे नमः। ॐ मृगबाणार्पर्णाय नमः। ॐ अनघाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ अनिदाय नमः। ॐ दीनसाधकाय नमः। ॐ संवत्सरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजवाहनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अवलोकणाय नमः। ॐ अवलोकणाय नमः। ॐ गणकर्त्रे नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परममन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलूधराय नमः। ॐ धन्विने नमः। ॐ स्थिराय नमः। ॐ स्थाणवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ चर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वाङ्गाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवृत्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ शमशानवासिने नमः। ॐ भगवते नमः। ॐ खीचराय नमः। ॐ गोचराय नमः। ॐ अर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। नमः। ॐ उन्मत्तवेशप्रच्छन्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ ऋषिरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अन्तर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगर्दभये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चन्द्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ ग्रहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्रया नमस्कर्त्रे नमः। ॐ मृगबाणार्पर्णाय नमः। ॐ अनघाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ अनिदाय नमः। ॐ दीनसाधकाय नमः। ॐ संवत्सरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजवाहनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अवलोकणाय नमः। ॐ अवलोकणाय नमः। ॐ गणकर्त्रे नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परममन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलूधराय नमः। ॐ धन्विने नमः। ॐ स्थिराय नमः। ॐ स्थाणवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ चर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वाङ्गाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवृत्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ शमशानवासिने नमः। ॐ भगवते नमः। ॐ खीचराय नमः। ॐ गोचराय नमः। ॐ अर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। ॐ उन्मत्तवेशप्रच्छन्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ ऋषिरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अन्तर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगर्दभये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय। सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चन्द्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ ग्रहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्रया नमस्कर्त्रे नमः। ॐ मृगबाणार्पर्णाय नमः। ॐ अनघाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ अनिदाय नमः। ॐ दीनसाधकाय नमः। ॐ संवत्सरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजवाहनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अवलोकणाय नमः। ॐ अवलोकणाय नमः। ॐ गणकर्त्रे नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परममन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलूधराय नमः। ॐ धन्विने नमः। ॐ स्थिराय नमः। ॐ स्थाणवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ चर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वाङ्गाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवर्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ शमशानवासिने नमः। ॐ भगवते नमः। ॐ खीचराय नमः। ॐ गोचराय नमः। ॐ अर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। ॐ उन्मत्तवेशप्रच्छन्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ ऋषिरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अन्तर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगर्दभये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चन्द्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ ग्रहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्रया नमस्कर्त्रे नमः। ॐ मृगबाणार्पर्णाय नमः। ॐ अनघाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ अनिदाय नमः। ॐ दीनसाधकाय नमः। ॐ संवत्सरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजवाहनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अवलोकणाय नमः। ॐ अवलोकणाय नमः। ॐ गणकर्त्रे नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परममन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलूधराय नमः। ॐ धन्विने नमः।